8th दशकम्। एवं तावत् प्राकृतप्रक्षयाल्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युग सहस्रमितानि अहानि तावन्मिताश्च रजने बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयम् आहुः अतो अस्य रात्रिम् अस्मादृशां पुनरहं मुखकृत्यतुल्यां सृष्टिं करोति अनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषं तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदप्तम् अधुना स्ववयोर्धरूपम् एकं परार्धम् अतिवृद्धिः वर्तते असौ तत्रान्यरात्रिजनितान् कथयामि भूमा पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामः त्वयि सन्निल्ये जगन्ति च त्वज्जठरं समीयुः तदा इदम् एकार्णवमासविश्वं तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्त्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधय इति आदिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशाय विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्म आत्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिं ततः त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतत् अम्भोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिः ध्वान्तमलं न्यकृन्तते सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवासविष्णो। 9th दशकम्।
स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्वित् इदम् अम्बुधा उदितम् इति अनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनताम् अगात् विकसदष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं त नालोकयन् क एष कमलोदरे महति निस्सहायो हि अहं कुतस्वित् इदम् अम्बुजं समजनीति चिन्ताम् अगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नाळरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयम् अतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनाळिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादते भवत् अनुग्रहैकाग्रही शतेन परिवत्सरैः दृढसमाधिबन्धोलसत् प्रबोधविशदीकृतः स खलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपम् अन्तर्दृशा व्यचष्टपरितुष्टधीः भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत् कटकहारकेयूरयुग् मणिस्फृतमेखलं सुपर्वीतपीताम्बरं कलायकुसुमप्रभं कलतलोल्लसत्कौस्तुभं वपुस्तदैभावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्टयादृशोः कुरुष्वधियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटे इति उदीर्य किरमाधता मुदितचेतसं वेधसं शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैः ईक्षतैः।